गणेशाय नमः। श्री गुरुभ्यो नमः। श्री सरस्वत्यै नमः। संस्कृतकथा। शबर्याः सेवा। शबरी भिल्लकुलीया। सा वने निवसति। मुनीनां सेवां करोति। सा प्रतिदिनं प्रातः शीघ्रम् उत्तिष्ठति। काष्ठानां सङ्ग्रहं करोति। कुटीराणां पुरतः स्थापयति। सूर्योदयं पूर्वं मार्गान् सम्मार्जयति। शिलाखण्डान् अपनयति च। एतादृशीं सेवां का करोति इति कोऽपि न जानाति। सर्वे आश्चर्यम् अनुभवन्ति। एकदा मतङ्गमहर्षिः रहसि स्थित्वा तस्याः सेवां पश्यति। सन्तुष्टः भवति। तस्याः समीपं गच्छति। आशीर्वादं करोति। तस्याः वासाय पर्णकुटीं व्यवस्थापयति। तां सीताराममन्त्रम् उपदिशति। कालः गच्छति। शबरी वृद्धा भवति। श्रीरामः तत् अरण्यम् आगच्छति। शबरी बदरीफलानि अर्पयति। रामः तानि खादति। सन्तुष्टः भवति। चिरं जीव इति आशीर्वादं करोति। धन्यास्मि। स्वस्ति।